एतत् समाप्तमासीत् लक्षणोपास्यते यस्य कृते एतत्तु प्रयोजनं यया प्रत्यायते सा स्यात् व्यञ्जना लक्षणाश्रया अभिधामूला व्यञ्जना लक्षणामूला व्यञ्जना अनेकार्थस्य शब्दस्य वाचकत्वे नियन्त्रिते इत्यादिकारकया अभिधामूला व्यञ्जनामुक्तवान् इदानीं लक्षणोपास्यते यस्य कृते एतत्तु प्रयोजनम् इत्यादिकारकया लक्षणामूला व्यञ्जनामुक्तवान् गंगायां कोशः इति लक्षणामूला व्यञ्जन उदाहरणं भवति अभिधामूल व्यञ्जन उदाहरणं भवति दुर्गालंकित विग्रहो मनसिजं समीरयं तेजसा इत्यादि श्लोकः एवं शाब्दीं व्यञ्जनां उक्त्वा आर्थीमा अभिधामूलाव्यञ्जना लक्षणामूलाव्यञ्जना इति प्रकारद्वयं शाब्दीव्यञ्जना इत्यस्याः द्वौ प्रकारौ शाब्दीव्यञ्जना आर्थीव्यञ्जन आर्थीव्यञ्जन आर्थीव्यञ्जना नाम अर्थतः अर्थनिष्ठा व्यञ्जनाया अस्ति सा शाब्दीव्यञ्जना शब्दनिष्ठा व्यञ्जना आर्थीव्यञ्जना अर्थनिष्ठा व्यञ्जना वक्तृबोद्धव्यवाक्यानाम् अन्यसन्निधिवाच्ययोः प्रस्तावदेशकालानां काकोश्चेष्टादिकस्य च वैशिष्ट्यात् अन्यमर्थं या बोधयेत् सार्थसंभवा व्यञ्जने इति संबध्यते वक्ता वक्तृ वक्ता बोद्धव्यः बोद्धव्यः नाम श्रोता यं प्रति वाक्यम् उच्यते वाक्येन यः बोधनीयः जनः सः बोद्धव्यः यतोहि यत्किञ्चित् अर्थज्ञापनार्थमेव वाक्यप्रयोगः भवति अर्थज्ञापनं नास्ति चेत् वाक्यप्रयोगः न भवति अर्थज्ञानं विनापि वाक्यप्रयोगः मया दृष्टा तर्हि ते मेड् उन्मत्ताः भवन्ति अर्थज्ञापनप्रयोजनं विना वाक्यान्तरं न भवति वाक्यं न भवति तस्मात् कश्चन बोद्धव्यः जनः भवति बोधव्यः बोधनीयः जनः सः श्रोता इत्यपि उच्यते सः बोद्धव्यः अत्र एवं वक्तृवैशिष्ट्यादपि अन्यार्थ अभिव्यञ्जनं कदाचित् श्रोतुः वैशिष्ट्यात् वक्ता तादृशः अस्ति इति कारणात् ईदृशव्यङ्ग्यार्थः कदाचित् प्रसङ्गे श्रोता तादृशः अस्ति तस्मात् तथार्थः श्रोता भिन्ना चेत् भिन्नव्यङ्ग्यार्थः श्रोतुः वैशिष्ट्यं तत्र व्यञ्जकं भवति कदाचित् वाक्यवैशिष्ट्यं कदाचित् अन्यसन्निधिः अन्यपदार्थस्य तत्र उपस्थितिः सन्निधिः समीपवर्तित्वम् अथवा वाच्यार्थः अर्थवैशिष्ट्यं वाच्यार्थः प्रस्तावः प्रस्तावः नाम प्रकरणं देशः स्थलं कालः काकुः चेष्टा इत्यादीनां वैशिष्ट्यात् अन्यम् अर्थं या बोधयेत् सा अर्थसंभवा व्यञ्जना अर्थतः जायमाना व्यञ्जना वक्तृवैशिष्ट्यादन्यमर्थं प्रतिपादयति सम्यगुदाहरणं भवति अथवा श्रोतुः वैशिष्ट्यं स्वीकुर्मश्चेत् ततोपि स्पष्टतया ज्ञातुं शक्नुमः गतोस्तमर्कः इति वाक्ये प्रयुक्ते सति गृहस्वामी गतोस्तमर्कः इति यदा वाक्यं प्रयुङ्क्ते तदा भृत्यः गामानेतुं प्रवर्तते पुत्रः सन्ध्यावन्दनार्थं प्रवर्तते पत्नी पाककार्यार्थं प्रवर्तते अत्र
श्रोतुः वैशिष्ट्यात् भिन्नः अर्थः श्रोता भिन्नः तस्मात् भिन्नः व्यङ्ग्यार्थः कदाचित् वक्तुः वैशिष्ट्यात् भवति वक्ता तादृशः तस्मादेव वक्तुः वैशिष्ट्यादपि व्यङ्ग्यार्थः भवति चोरः एव कथयति गतोस्तमर्कः तर्हि चौर्यं कर्तव्यमस्ति मया स्पष्टं वक्तुः वैशिष्ट्यात् स्वयं ब्रह्मचारी एव कथयति गतोस्तमर्कः संध्यावन्दनं मया कर्तव्यमिति स्वयमेव प्रतिपद्यते स्ववाक्ये तत् वक्तुः वैशिष्ट्यात् तथा भवति कदाचित् श्रोतुः वैशिष्ट्यात् वक्तुः वैशिष्ट्यात् एवं नानांशाः सन्ति वाक्यम् अन्यसन्निधिः वाच्यार्थः प्रस्तावः देशः कालः इत्यादीनां वैशिष्ट्यात् इत्यादीनां वैशिष्ट्यं यदस्ति विशिष्टत्वं तदेव कारणत्वेन स्वीकृत्य व्यञ्जन अन्यमर्थं प्रतिपादयति वक्त्रादिवैशिष्ट्यं निमित्तं तन्निमित्तमाश्रित्य व्यञ्जन अन्यमर्थं प्रतिपादयति सा व्यञ्जना अर्थीयव्यञ्जना अर्थसम्भवा तस्य इदानीं सोदाहरणं प्रदर्शनं करोति तत्र वक्तृवाक्यप्रस्तावदेशकालवैशिष्ट्ये यथा ओ बहवः अंशाः सन्ति वक्तृवाक्यप्रस्तावदेशकालवैशिष्ट्ये ओ बहूनि वैशिष्ट्यानि एकस्मिन् श्लोके एव अस्ति इति तेन श्लोकेन दर्शयति वक्तृवैशिष्ट्यं वाक्यवैशिष्ट्यं प्रस्तावैशिष्ट्यं देशवैशिष्ट्यं कालवैशिष्ट्यम् इति पञ्चवैशिष्ट्यानि अत्रैव प्रतिपाद्यन्ते यथा मम इति वदति अस्यैव श्लोकः ग्रन्थकारस्यैव अयं श्लोकः कालो मधुः कुपित एष च पुष्पधन्व धीरावहन्ति रतिखेदहराः समीराः केलीवनीयमपि वञ्जुलकुञ्जमञ्जुः दूरे पतिः कथय किं करणीयमद्य एवं वर्णनमस्ति अयं कालः मधुः मधुः वसन्तः वसन्तकालः पुष्पधन्वा एषः पुष्पधन्वा पुष्पधन्वा नाम मन्मथः पुष्पबाणः पुष्पचापः पुष्पधन्वा मन्मथः इत्युच्यते सः धनुषि पुष्पं बाणरूपेण आरोपयति पुष्पं धनुषि यस्य भवति सः पुष्पधन्वा अतः चक्रं पाणो भवति यस्य सः चक्रपाणिः इति वदति पुष्पं धनुषि भवति यस्य पुष्पधन्वा पुष्पधन्वा अयं मन्मथः अपि कुपितः कुपितः नाम उद्दीपितः अस्ति तीव्रः अस्ति इत्यर्थः मन्मथः कामः अपि तीव्रः अस्ति कालः अयं वसन्तः पुनः रतिखेदहराः धीराः समीराः वहन्ति रतिखेदहराः रतिकालिकश्रमनिवारकाः धीराः अत्यन्तं दृढाः समीराः वायवः वहन्ति चलन्ति प्रवहन्ति रतिकालिक श्रम हराः श्रमनाशकाः वायवः समीराः धीराः धीराः नाम स्थिराः दृढाः
समीर शब्द से अर्थ वायु समीर मारुत मरुत जगत प्राण समीरण अमरकोश इयम केलीवनी अपि वंजुल कुंज मंजु एषा केलीवनी क्रीडोद्यान वनी इति स्त्रीलिंगे उच्यते वनम वनी इत्यप्यस्ति वनी जगन्नाथ पंडितस्य पद्यमस्ति खलु प्रसिद्ध अस्माकम् एवं ज्ञानमस्ति वनशब्दः क्लीवलिंगे भवति स्त्रीलिंगे अप्यस्ति यवनी नवनीत कोमलांगी शयनीय यदि लभ्यते कदाचित अवनी तलमेव साधु मन्नी नवनी माघवनी विनोद हेतु न वनी माघवनी विनोद हेतु माघवनी वनी अपि विनोद हेतु न भवति माघवनी नाम मघवत् संबंधिनी मघवा नाम इंद्र मघवत् संबंधिनी वनी स्वर्गलोके किंचित् उद्यानमस्ति इंद्रस्य तदपि सुखकारकं न भवति यदि नवनीत कोमलांगी यवनी लभ्यते यवनानाम आस्थाने अयमासी जगन्नाथ मुस्लिम इस्लाम जनानाम आस्थाने अयमासी शाहजहान इति देहली नृपति पूर्वकाले आसीत् तस्य आस्थाने अयम आस्थान विद्वान आसीत् जगन्नाथ पंडित तस्य विवाह कयाचित् यवनकन्यया जातः तत्काले सः एवं कथयति स्म यवनी नवनीत कोमलांगी शयनीये यदि लभ्यते कदाचित् मंचे यदि कदाचित् लभ्यते तर्हि अवनी तलमेव साधु अवनी तलमेव साधु किं तत् एसी रूम तदित्यादि किमपि नावश्यकम् इत्यतः इंद्रस्य वनमपि वेस्ट नवनी माघवनी विनोद हेतु तत्र वनी इति प्रयोगः वनी नवनी माघवनी विनोद हेतु केली वनी इयम् क्रीडावनम् एतत् अपि वञ्जुलकुञ्जमञ्जु वञ्जुलवृक्षः इति मया न ज्ञायते वञ्जुलवृक्षः वञ्जुलवृक्षः एवं लघुवृक्षः भवति एवं बुश् बुशस् भवन्ति तथा भवति इत्युच्यते वञ्जुलवृक्षः वञ्जुलवृक्षः उद्यानयोग्यः यतोहि वने उद्याने दीर्घवृक्षः तथा न शोभते उद्यानवने एवं लघु लघु वृक्षः भवति तस्मात् वञ्जुलवृक्षः तत्र प्रायः आसीत् वञ्जुलकुञ्जमञ्जुः वञ्जुलकुञ्जं कुञ्जं नाम समूहः वञ्जुलसमूहेन मञ्जुः नाम रमणीया मनोज्ञं मञ्जुमञ्जुलम् अमरकोशे उच्यते खलु मनोज्ञं मञ्जुमञ्जुलं सुन्दरं रुचिरं चारु मनोज्ञं मञ्जुमञ्जुलं कान्तं मनोरमं रुच्यं मञ्जुनाम सुन्दरं वञ्जुलकुञ्जैः मञ्जुः केलीवनी केलीवनं तथा वञ्जुलकुञ्जैः सुन्दरम् अस्ति पतिः दूरे अस्ति काचित् कामोद्रिक्ता काचित् महिला इदं वाक्यं वदन्ती अस्ति मम पतिरपि दूरे अस्ति प्रवासे अस्ति पतिरपि इदानीं नास्ति कथय किं करणीयमद्य
सखीं प्रति उक्तिः भवति हे सखी अद्य किं करणीयं कथय पतिः समीपे नास्ति तथापि किं किं जातं वसन्तकालः समुपस्थितः अस्ति पुनः मन्मथः कुपितः मन्मथः कुपितः शब्दस्य अर्थः मन्मथः कामो भावम् अत्यन्तम् उद्दीपयन् अस्ति पुष्पधन्वा कुपितः मन्मथः पुनः रथिखेदहराः धीराः समीराः वहन्ति रतिक्रीडा क्रियते चेत् यदि श्रमः जायते तर्हि श्रमनिवारकाः वायवः अपि सम्यगत्र प्रवहन्ति इयं केलीवनी अपि वञ्जुलवृक्षैः मञ्जुः रमणीया अस्ति पूर्वकाले परस्त्रीपुरुषसङ्गादिकम् अथवा स्वपुरुषसङ्गं वा कुत्रचित् बहिः प्रदेशे यदि कर्तुमिच्छन्ति जनाः तर्हि वञ्जुलवृक्षाणां कुञ्जमध्ये कुर्वन्ति स्म इत्युच्यते अन्ये एतत् न दृश्यते ये मार्गगन्तारः एवं गच्छन्ति वञ्जुलकुञ्जानां मध्ये तस्मात् तावत् तथात् वञ्जुलकुञ्जानि सन्ति चेत् तत्र आच्छादनं भवति आच्छादनं भवति चेत् किं भवति अन्यैः द्रष्टुं न शक्यं तस्मात् स्थलमपि सम्यगस्ति किन्तु पतिः नास्ति पतिस्तु दूरे दूरे पतिः तर्हि किं करणीयम् अद्य किं करणीयम् इति काचित् नायिका सखीं पृच्छति किं किं सा विवक्षति इति न ज्ञायते झटिति न ज्ञायते किं करणीयम् अयं श्लोकः कुत्र श्रीहर्षकाव्ये अस्ति मम यथा मम स्वयमेव सः उक्तः भवद्भिः वृथा एव महाकाव्यानाम् उद्घाटनं वर्धेतत् इति न कर्तव्यम् आवश्यकता नास्ति ममैव पद्यते अन्यथा चिन्तयेयुः कुत्र अस्ति अहं सोर्स् सोर्स् कुत्र इति चिन्तयेयुः तथा नास्ति मम एव पद्यं तर्हि भवतः पद्यानां प्रसिद्ध्यर्थं भवता पद्यमुक्तं वा स्वग्रन्थे स्वीयपद्यं किञ्चित् प्रसिद्ध्यर्थम् अन्यथा स्वश्लोकाः केवलं तत्र प्रकोष्ठे एव तिष्ठन्ति तथापि नास्ति संक्षेपेण प्रतिपादनं कर्तव्यं संक्षेपेण प्रतिपादनीये वक्तृवाक्यादि नाना वैशिष्ट्यानां एकेन श्लोकेनैव प्रदर्शनं शक्यं तस्मात् झटिति मनसि इत्थं स्फूर्तम् अयं श्लोकः अस्ति खलु केवलं तावता चिन्तनेनैव प्रदत्तं प्रसिद्ध्यादिदृष्ट्या न इति दर्पणकारः नानावैशिष्ट्यानि प्रतिपादनीयम् अस्ति अत्र वक्तृवैशिष्ट्यं वक्ता या वक्त्री या अस्ति अत्र तद्वैशिष्ट्यं वक्त्री इदानीं कामुकस्त्री अस्ति कामुकस्त्री अस्ति तस्मादेव प्रच्छन्नकामुकः कश्चन आनीयता इति व्यङ्ग्यार्थः प्रच्छन्नकामुकः आनीयत पतिः नास्ति किं करणीयं मन्मथस्तु कुपितः कश्चन प्रच्छन्नकामुकः अन्यः पुरुषः कोऽपि त्वया आनीयत अरेञ्ज् करोतु इति वदति प्रच्छन्नकामुकस्त्वया प्रेष्यतामिति सखीं प्रति कयाचित् विज्यते साक्षात् न उक्तं किं कर्तव्यमिदानीम् इति वदति
सत्यं नायिका कथयति चेत् सख्या तत् कार्यं भवति तथैव कार्यं भवति कश्चन प्रभुः कथयति दीर्घकालपर्यन्तं प्रयाणं कृतवान् आतपः अपि महान् अस्ति मम कूप्यां जलं नास्ति किं कर्तव्यं किं करणीयम् इदानीं शीघ्रं जलम् आनयतु कुत्रचित् गत्वा तथैव इति वक्तृवैशिष्ट्याद्व्यङ्ग्यार्थः भवति इदानीम् अन्यत् वाक्यवैशिष्ट्यम् अस्मिन् वाक्ये किम् अस्ति विभावादिप्रतिपादनं कृतमस्ति विभावः अनुभावः सञ्चारिभावः सर्वे एव सन्त्यते तदेव वाक्यस्य वैशिष्ट्यम् उद्दीपनविभावः प्रधानतया प्रतिपादितः अस्ति उद्दीपनविभावः उद्यानं वञ्जुलकुञ्जमञ्जुः प्रतिखेदहराः समीराः सन्ति वसन्तकालः उद्दीपनविभावः एतेनापि अयमेव अर्थः पोषितो भवति तद्वैशिष्ट्यात् अपि व्यञ्जनं पुनः प्रस्तावः प्रस्तावः नाम प्रसङ्गः प्रकरणं प्रकरणमपि तथैव अस्ति पतिः दूरे अस्ति विरहपीडिता एषा अस्ति कामेन उद्रिक्ता अस्ति एवं कामोद्रिक्तावस्था एव प्रकरणं भवति प्रसङ्गः एव तथा प्रस्तावः देशः केलीवनम् एकान्तप्रदेशः वञ्जुलकुञ्जादिभिः युक्तः अनुकूलः प्रदेशः जनसम्मर्दप्रदेशः नास्ति तद्देशवैशिष्ट्यादपि प्रच्छन्नकामुकः प्रेष्यतामिति व्यङ्ग्यार्थः एव भवति पुनः कालवैशिष्ट्यं वसन्तकालः कामोद्दीपकः इति कविसमयः अस्ति तद्वैशिष्ट्यमस्ति आगतं कालवैशिष्ट्यं सर्वमागतम् एवं बहुभिः वैशिष्ट्यैः प्रच्छन्नकामुकः प्रेष्यताम् इति अर्थः भवति किं सम्प्रति इत्यस्मिन् अर्थे अपि अद्य शब्दः प्रयुज्यते शाकुन्तले अस्माभिः दृष्टमासीत् अद्य इति शब्दः सम्प्रति इत्यस्मिन् अर्थे तथाप्यस्ति कालो मधुः कुपित एष च पुष्पधन्वा तीरावहन्ति रतिखेदहराः समीराः केलीवनीयमपि वञ्जुलकुञ्जमञ्जुः दूरे पतिः कथय किं करणीयमद्य रमणीयश्लोकः अस्य छन्दो गतिः रमणीया अस्ति वसन्ततिलकाछन्दसि एवं सारल्येन पद्यं पठ पद्यस्य निर्माणे क्लेशः नानुभूतः सरलपद्यं कालिदासपद्यवत् कालो मधुः कुपित एष च पुष्पधन्वा तीरा वहन्ति रतिखेदहराः समीरा दर्पणकारस्य केचन श्लोकाः अत्र ग्रन्थे लभ्यन्ते रमणीयश्लोकाः एवं व्यङ्ग्यार्थः अत्र एतं देशं प्रति शीघ्रं प्रच्छन्नकामुकस्त्वया प्रेष्यता
अस्ति वक्त्रादि वैशिष्ट्येन अर्थः उपलभ्यते। बोद्धव्य वैशिष्ट्ये यथा बोद्धव्य वैशिष्ट्यम् बोद्धव्यः जनः नाम श्रोता श्रोतुः वैशिष्ट्यात् व्यंग्यार्थः वक्तुः वैशिष्ट्यात् न श्रोतुः निशेषच्युतचन्दनं स्तनतटं निर्मृष्टरागोथरो नेत्रे दूरमनञ्जने पुलकिता तन्वी तवेयं तनुः मिथ्यावादिनि दूति बान्धवजनस्य ज्ञातपीडागमे जनस्याज्ञातपीडागमे वापीं स्नातुमितो गतासि न पुनस्तस्या समस्यान्तिकम्। निःशेषच्युतचन्दनं स्तनतटं निर्मृष्टरागोचरः नेत्रे दूरमनञ्जने पुलकिता तन्वी तवेयं तनुः मिथ्यावादिनि दूति बान्धवजनस्याज्ञातपीडागमे वापीं स्नातुमितो गतासि न पुनस्तस्या समस्यान्तिकम्। एषः श्लोकः कस्य इति न ज्ञायते। केचन वदन्ति तत्र विज्जिका इति काचित् कवयित्री आसीत् विज्जिका, तस्याः श्लोकः इत्यपि वदन्ति न ज्ञायते। यः कौमारः रस एव हि वडः इति श्लोकः अस्ति, सः श्लोकः विज्जिकायाः श्लोकः। सा दण्डिनः काले आसीत् विज्जिका, नीलोत्पल दलश्यामां विज्जिकां माम् अजानता वृथैव दण्डिना प्रोक्ता सर्वशुक्ला सरस्वती। विज्जिका अत्र किं जातं, काचित् नायिका सखीं प्रेषितवती, कुत्र नायकं प्रति प्रेषितवती, कस्याः कश्चन प्रेमी जनः अस्ति तं प्रति प्रेषितवती, तम् आह्वयतु ते नायिका सखीं प्रेषितवती, सखी गत्वा आगतवती, तत्र गत्वा आगतां सखीं प्रति नायिकायाः इदं वचनम्। निःशेषच्युतचन्दनं स्तनतटं, स्तनतटं नाम स्तनस्य अग्रभागः, स्तनतटम् इत्युच्यते। स्तनतटं निःशेषच्युतचन्दनं स्तनतटे स्तनयोः अग्रभागे चन्दनं पूर्णतया च्युतं, निःशेषं नाम पूर्णतया समग्रतया, शेषः किञ्चित् अवशेषः यथा न भवति तथा निःशेषम् इत्युक्ते स्तन अग्रभागः चन्दनच्युतः, न च्युतचन्दन च्युतः चन्दनः यस्मात् सः च्युतचन्दनः, अत्र तटशब्दः क्लीबलिङ्गे गृहीतः च्युतः चन्दनः यस्मात् तत् तटः तटं तटि इति लिङ्गत्रयेपि तटशब्दप्रयोगः। अधरः निर्मृष्टरागः, नीचोष्ठः मार्जितरागः, तस्य लिप्स्टिक् इति यदुच्यते तत् पूर्णतया निर्मृष्टं मार्जितं प्रक्षालितमस्ति अपगतमस्ति। अधरः निर्मृष्टरागः, रागः नाम लिप्स्टिक्, अर्थात् रागरहितः अधरः निचोष्टः अस्ति। नेत्रे दूरम् अनञ्जने, नेत्रद्वयं यदस्ति, नेत्रं नेत्रे द्वे नेत्रे दूरं किञ्चित् दूरभागे, अत्र न अस्मात् किञ्चित् दूरभागे अनञ्जने अञ्जनरहिते, अञ्जनं नाम कज्जलं, कज्जलरहिते दूरे अनञ्जने
न विद्यते अंजनम ययो होते अनंजने कज्जल रहिते नेत्रे किंचित दूरभागे समीपभागे किंचित अस्ति अत्र किंतु अत्र तु नास्ति पूर्वकाले किं क्रियते स्म एवम् अंजनम् अत्र प्राचीन चलचित्रादिषु वयं पश्यामः एवं भवति दूरम् अनंजने दूरभागे अंजनरहिते नेत्रे पुनः तव एषा तन्वी तनु तव इयं तन्वी तनु तव एषा कृशा तनु कृशः देह तन्वी नाम कृशा तनुः देह तनु शब्द स्त्रीलिंगे तन्वी तनु कृशो देहः पुलकिता रोमांचिता अस्ति ये धूती मिथ्यावादिनी ये मिथ्यावक्त्री मिथ्याभाषिणी बांधवजनस्य अज्ञातपीडागमे बांधवजनः आत्मीयजनः आत्मीयजनस्य पीडागमं पीडायाः आगमनं पीडायाः उपस्थितिं न ज्ञातवती अज्ञातः पीडागमः ययासा अज्ञातपीडागमः पीडागमः नाम पीडायाः कष्टस्य आगमनं पीडागमः पीडागमः यया न ज्ञातः बान्धवानां पीडा सा अज्ञातपीडागमः संबोधने किं भवति पीडागमे इति संबोधनम् अर्थात् नायिका वस्तुतः आत्मीया तस्याः पीडम् अज्ञातवती धूती अरे धूती धूती अस्ति सा त्वं इतः वापीं स्नातुं गता असि वापी स्नानार्थं गता अधमस्य अंतिकं न गता तस्य अधमस्य तस्य दुष्टस्य दुराचारयुक्तस्य अंतिकं समीपं त्वं न गता वापीं स्नातुं गता वापी नाम तत्र ओपन वेल भवति वापी अत्र वापी भवति सः वापी ओपन सरोवरः भवति वाप्याः चतुर्षु तटेषु सोपानानि भवन्ति दृष्टमस्ति वा तथा चतुर्षु तटेषु सोपानानि भवन्ति मध्ये सरोवरः भवति तत् वापी इत्युच्यते कूपः नाम अस्माभिः यत् बृहत् कूपः निर्मीयते कूपः इङ्ग्लिश् मध्ये वेल् इत्युच्यते वापीकूप तडागादि इत्यादिकम् उच्यते अत्र विद्यमानं यदस्ति एतत् तडागं भवति अथवा तटाकम् इत्यपिच्यते सोपानपङ्क्तिः निर्मीयते पुनः तत्र स्नानादिकं क्रियते कल्य तत् वापी इत्युच्यते त्वं वापीं प्रति स्नातुं गतासि अधमस्य अन्तिकं न गता अस्याः प्रियतमः अस्ति या नायिका अत्र अस्ति अस्याः प्रियतमः अस्ति प्रियतमम् आह्वयतु इति दूतीं प्रेषितवती एषा नायिका एषा नायिका वस्तुतः कामबाधया पीडिता आसीत् तस्मात् किं कृतवती प्रियतमं प्रति दूतीं प्रेषितवती पूर्वकाले ईमेल् फोन् इत्यादिकं नासीत् फेस्बुक् दूती एव प्रेष्यते स्म पुनः पोस्ट् आफीस् कोरियर् इत्यादिकमपि नास्ति दूती आगतवती पुरस्तात् स्थिता तदा एषा उक्तवती त्वं वापीं स्नातुं गता किमर्थं चिह्नं दृश्यते चिह्नम् इत्थमस्ति स्तनतटं स्तन अग्रभागः
निःशेषच्युतचंदन अस्ति, पूर्णतया गलितचंदन। पूर्वकाले स्त्रियः स्तनयोः पूर्णतया चंदनलेपनं कुर्वन्ति स्म इति ग्रन्थैः ज्ञायते। किन्तु स्तनयोः चंदनः पूर्णतया गलितः नास्ति, अग्रभागे गलितः। एवं स्नानं क्रियते चेत् स्तनस्य अग्रभागे जलस्पर्शः जातः इति कारणात् चंदनं गलितम्। अधरः निर्मृष्टरागः, अधरभागः यः अस्ति अयं रागरहितः जातः। उपरि ओष्ठः यः अस्ति अत्र रागः अस्ति। जलपातः इत्थं भवति प्रायः स्नानकाले, अत्र तु अस्ति। नेत्रे दूरमनञ्जने, नेत्रद्वयं किञ्चित् दूरभागे अञ्जनरहितम्, अत्र तु अस्ति। जलं सम्यक् तत्र न स्पृशति स्थाने। पुनः तव इयं तन्वी तनुः पुलकिता, तव इया इयं कृशा तनुः अपि रोमाञ्चिता अस्ति। तो हि वाप्ये स्नानं क्रियते चेत् किं भवति? उष्ण शीतजले स्नानं कर्तव्यं भवति। शीतजलस्नानानन्तरं किञ्चित् शीतं स्पृष्टमिव भवति देहे, तदा रोम एवम् अञ्जितं भवति शीतकारणात्। मिथ्यावादिनी नायकं प्रति उक्त्वा आगतवती अहम् इति उक्तवती सा। अरे मिथ्यावादिनी, बान्धवस्य आत्मीयस्य पीडागमनं न ज्ञातवती दूती। त्वं वापीं स्नातुम् इतः गत, पुनः तस्य अधमस्य अन्तिकं न गतासि। मिथ्या कथयसि किं? तावदहं जानामि इत्युक्तवती। तदा सा दूती अवगतवती। तत्र दर्पणकारः किं विवृणोति? अत्र तदन्तिकमेव रन्तुं गतासीति विपरीतलक्षणया लक्ष्यं, तस्य च रन्तुमिति व्यङ्ग्यप्रतिपाद्यं दूतीवैशिष्ट्यादबोध्यते। सत्यम्। वापीं स्नातुं गतासि इति वदति। प्रकरणं किं जातं? व्यङ्ग्यार्थः इत्थं भवति, एषा नायिका स्वीयकामबाधानिवारणार्थं तस्य प्रियतमं नायकं सखीद्वारा न दूतीद्वारा आहूतवती। आह्वानार्थं दूती प्रेषिता। किन्तु सः किं कृतवान्? सः नायकः किं कृतवान्? अनया साकमेव टिङ्ग् टाङ्ग् कृतवान्। या दूती अस्ति तया साकं कृतवान्। सः सम्यक् टिङ्ग् टाङ्ग् कृत्वा गच्छतु इति प्रेषितवान्। एषा तथा टिङ्ग् टाङ्ग् प्राप्य आगतवती। ते समाधौ सन्ति, ते तत् समाधौ कथं तद्दृश्यते इति तु चिन्तयेयुः, कथं किं किं जातं। एवं नायकः अन्यथा एव कृतवान्। तत् मया ज्ञायते इति वदति। तत् वापी स्नानवृत्तान्तं वृथा आरोप्य वदति। वृथा आरोप्य वदति इति कथं ज्ञायते? अधमशब्दप्रयोगः। वस्तुतः अस्याः प्रियतमः खलु अधमस्य अन्तिकं गतासि न गतासि इति उक्तवती। अधमस्य अन्तिकम् इति सम्प्रति प्रयोगः।
प्रेषणकाले पूर्वं मम प्रियतमः इति शब्दप्रयोगः अस्याः आसीत् इदानीम् अयम् अधमः इति स्वीकृतवती तर्हि कः अर्थः मां त्यक्त्वा तां भुक्तवान् तस्मात् अधमः त्वामेव सः भुक्तवान् चिह्नं कथं दृश्यते निःशेषच्युतचन्दनं स्तनतटं स्तनयोः अग्रभागः चन्दनरहितः स्तनमर्दनकारणात् चन्दनरहितो जातः स्नानकारणादपि इति पूर्वमुक्तवती अत्रापि अन्वयः भवति पुनः अधरः निर्मृष्टरागः अधरपानात् अधरे रागः नास्ति उपरि रागः अस्ति पुनः नेत्रे दूरम् अनञ्जने नेत्रस्य अत्र दूरभागे अञ्जनं नास्ति अर्थात् तत्र मुखादिस्पर्शेन वा हस्तस्पर्शेन वा अत्र किं जातमस्ति मार्जितमस्ति अञ्जनम् पुलकिता तन्वी इयं तनु तव देहः अपि रोमाञ्चितः अस्ति आनन्दकारणात् ओ मया अद्य टिङ्ग्टाङ्ग् प्राप्तं कीदृशं वृत्तान्तं वदतु इयं दूती नायकसमीपं गत्वा उक्त्वा समागतवती अहम् इति उक्तवती अत्र समागत्य सा मिथ्यावादिनी त्वं मिथ्यावक्त्री असि वापीं स्नातुं त्वं गता खलु इति कथयति एषा अधमस्य अन्तिकं न गता पश्यतु इदानीं प्रियतमः अधमः इत्युच्यते अधमः इति प्रियतमं कथयति चेत् अधमत्वं सः कृतवान् पूर्वं दूती यदा तत्र गता अधमत्वं कृतवान् अधमशब्दप्रयोगात् वस्तुतः रन्तुं गता असि वापीं तस्य अन्तिकं रन्तुम् एव गता असि इति व्यङ्ग्यार्थः किं मिथ्या हा सम्भवति मिथ्यावादिनी अत्र तदन्तिकमेव रन्तुं गता आसीति विपरीतलक्षणं तदन्तिकं न गता तदन्तिकमेव गता उपकृतं बहु तत्र किमुच्यते अपकृतम् उल्टार्थः यतो यत् वक्ता स्वयं जानाति अत्रापि वक्त्री जानाति उपकृतम् अपकृतम् इत्यर्थः स्वीकृतः खलु तथैव तदन्तिकमेव गता आसीत् विपरीतलक्षण ततः परं तस्य रन्तुम् इति व्यङ्ग्यार्थप्रतिपाद्यं दूतीवैशिष्ट्यात् व्यङ्ग्यप्रतिपाद्यं दूतीवैशिष्ट्यात् एवं किमर्थं भवति गता असि तस्य अन्तिकं रन्तुं गता असि इति न वक्तव्यम् तस्य अन्तिकं न गता आसीत् इति उक्तवती गता आसीति लक्षणार्थम् उपकृतम् अपकृतम् इति अर्थं तद्वत् न गतासि इति उक्तवती तर्हि गतासि इति लक्ष्यार्थं व्यङ्ग्येन किं भवति रन्तुम् इति व्यङ्ग्यार्थः भवति रन्तुं गता आसीत् इति फलं भवति अन्ते
रन्तुं गता आसीति लक्ष्यार्थः इति लिखितः न भवति कन्फ्यूशन् कृतः तदन्तिकम् एव गता आसीत् तस्य अन्तिकं न गता आसीत् उक्तवती अन्तिकम् एव गता आसीत् तावदेव भवति व्यङ्ग्यार्थः कः रन्तुं तस्य समीपं किमर्थं गच्छति दो एव स्था चेत् अन्तिकं गता आसीत् नाम तत्र गत्वा रतिं कृतवती इत्यर्थः एतत् द्वितीयवैशिष्ट्यात् लभ्यते द्वितीयवैशिष्ट्यं द्वितीया द्वितीय दूत्याः वैशिष्ट्यं दूत्याः देहचिह्नादिकं तथा आसीत् दूत्याः कार्यादिकं दृष्ट्वा एव खलु उच्यते इदानीमेव दूतीवैशिष्ट्यात् लभ्यते अर्थात् दूती अत्र का अस्ति बोद्धव्या अस्ति वाक्येन वाक्येन प्रतिपाद्या अस्ति सा श्रोत्री अस्ति तद्वैशिष्ट्यात् व्यङ्ग्या दूत्याः तादृशचिह्नादिद्वारा व्यङ्ग्यार्थः अत्र प्रतिपाद्यते श्रोतुः जनस्य वैशिष्ट्यात् व्यङ्ग्यार्थः